नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् 39 सर्गः। करगताभेदनम्। करं तु विरतं रामः गदापाणिमवस्थितं मृदुपूर्वं महातेजाः परुषं वाक्यमब्रवीन्। गजाश्वरथसंवादे बले महति तिष्ठता कृतं सुदारुणं कर्म सर्वलोकजुगुप्सितम्। उद्वेजनीयो भूतानां नृशंस पापकर्मकृत् त्रयाणामपि लोकानां ईश्वरोऽपि न तिष्ठति। कर्मलोकविरुद्धं तु कुर्वाणं क्षणदाचर दीष्णं सर्वजनो हन्ति सर्पं दुष्टमिवागतं। लोभात् पापानि कुर्वाणः कामाद्वा यो न बुध्यते कृष्ट पश्यति तस्यान्तं ब्राह्मणी करकादिव। वसतो दण्डकारण्ये तापसान् धर्मचारिणः किं नु हत्वा महाभागान् फलं प्राप्स्यसि राक्षस। न चिरं पापकर्माणः क्रूरा लोकजुगुप्सिताः ऐश्वर्यं प्राप्य तिष्ठन्ति शीर्णमूला इव द्रुमाः। अवश्यं लभते जन्तुः फलं पापस्य कर्मणः घोरं पर्यागते काले द्रुमपुष्पमिवार्तवम्। न चिरात् प्राप्यते लोके पापानां कर्मणां फलं सविषाणामिवान्नानां भुक्तानां क्षणदाचर। पापमाचरतां घोरं लोकस्याप्रियमिच्छताम् अहमासादितो राज्ञा प्राणान् हन्तुं निशाचर। अद्य हित्वा मया मुक्ताः शराकाञ्चनभूषणाः विदार्य निपतिष्यन्ति वल्मीकमिव पन्नगाः। ये त्वया दण्डकारण्ये भक्षिता धर्मचारिणः तानद्य निहतः सङ्ख्ये ससैन्योऽनुगमिष्यसि। अद्य त्वां विहतं बाणैः पश्यन्तु परमर्षयः निरयस्तं विमानस्ताः। ये त्वया हिंसिताः पुनः प्रहरत्वं यथा कामं कुरु यत्नं कुलादम। अद्य ते पातयिष्यामि शिरस्तालफलं यथा। एवमुक्तस्तु रामेण क्रुद्धः संरक्तलोचनः प्रत्युवाच करो रामं प्रहसन् क्रोधमूर्छितः। प्राकृतान् राक्षसान् हत्वा युद्धे दशरथात्मज आत्मना कथमात्मानम् अप्रशस्यं प्रशंससि। विक्रान्ता बलवन्तो वा ये भवन्ति नरर्षभाः कथयन्ति न ते किञ्चित् तेजसा स्वेन गर्विताः। प्राकृतास्त्वकृतात्मानः लोके क्षत्रियपांसनाः निरर्थकं विगत्तन्ते यथा राम विगत्तसे। कुलं व्यपदिशन् वीरः समरे कोऽभिधास्यति मृत्युकाले हि सम्प्राप्ते स्वयमप्रस्तवेस्तवम्। सर्वतैव लघुत्वं ते कथनेन विदर्शितं सुवर्णप्रतिरूपेण तप्तेनेव कुशाग्निना। न तु मामिह तिष्ठन्तं पश्यसि त्वं गदाधरं दरादरमिवाकम्प्यं पर्वतं तादुभिच्छितं। पर्याप्तोऽहं गतापाणिः हन्तुं प्राणान् रणे तव त्रयाणामपि लोकानां पाशहस्त इवान्तकः। कामं बह्वपि वक्तव्यं त्वयि वक्ष्यामि न त्वहम्। अस्तं गच्छेद्धि सविता युद्धविघ्नस्ततो भवेत्। 14 सहस्राणि राक्षसानां हतानि ते त्वद्विनाशात् करोम्येषः तेषामस्त्रप्रमार्जनम्।
इत्युक्त्वा परमक्रुद्धः तां गदां परमाङ्गदः करचिक्षेप रामाय प्रदीप्तमशनिं यतां करबाहुप्रयुक्ता सा प्रदीप्ता महती गदा भस्मवृक्षां स गुल्मां च कृत्वा तत्समीपतः तामापतन्तीं ज्वलितां मृत्युपाशोपमां गदाम् अन्तरिक्षगदां रामः चिच्छेद बहुधा शरैः सा विशीर्णा शरैर्भग्ना पपात धरणीतले गदा मन्त्रौषधबलैः व्यालीव विनिपातिताम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे करगदाभेदनं नाम 39 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।